पन्थाः इति मया प्रतिपादितम्। अतः अपि च यदि अवसरः तन्निरूपणे महान् श्रमः वर्तते इत्यपि च उक्तम्। इदानीं पुनः पक्षयोः अनुचानतया आगतयोः मध्ये विचारः क्लेशाय कल्पते। उभयम् अदुष्टम् इति स्वीक्रियताम् इदानीम्। श्रूयमाणार्थस्य गतिः वक्तव्या इत्येव न तत्र वदामि। परन्तु कथं श्रूयमाणः अर्थः कथमागतः तद्द्रष्टव्यम्। अत्र वस्तुतः यागः विधातव्यः यागः, यागः विहितश्चेत् कथं कर्तव्यः इति कर्तव्यताकाङ्क्षायां निर्वापस्तु आगमिष्यत्येव। तादृशं निर्वापम् इदं पदं अनुवदति इति तत्र तस्य बाधः कुतो न भवति, सः भवद्भिः बाध्यते चेदपि प्राप्त एव, बाधितुं न शक्यते भवद्भिः। तत्र अस्य वाक्यस्य तात्पर्यं नास्ति चेदपि निर्वापः आगमिष्यत्येव। अत्र तु तथा नास्ति, प्राशस्त्ये भवद्भिः तात्पर्यं कल्पयित्वा स्वार्थेपि तात्पर्यं कल्पनीयं, तदा एव स्वार्थसिद्धिः भविष्यति। तत्र अत्र च अन्तरमस्ति। तत्र तु निर्वापः अतिदेशेन आगच्छति। एवं तत्र तु तत्र गौणीगर्भलक्षणा तत्र तु तत्रापि स्वारसिकार्थः यः वर्तते सः प्रमाणमित्येव नाङ्गीक्रियते तत्रापि तत्सिद्धिपीठिकायामपि। अतः मया तदेव आदौ उक्तं, मया आदौ किमुक्तं, सत्यत्वं वा असत्यत्वं वा किमपि न निर्णीयते। अर्थवादेन वैश्वदेव कर्तृकत्वम् अस्ति नास्ति इति उभयं न निर्णीयते, इदं वैश्वदेव परम प्रशस्तम् इत्येव निर्णीयते इति मया आदौ एव उक्तं। न स्वीकर्तव्यम् इत्येव मया उक्तम्। कुतो न स्वीकर्तव्यम् इत्युक्ते कथं स्वीकर्तुं शक्यते विश्वदेवकर्तृकत्वं ज्ञातं चेत्? विश्वदेवकर्तृकत्वे किं प्रमाणं? तदेव भूतार्थवादस्तद्धानादिति वाक्यं परित्यक्तं भवति। भूतार्थवादस्तद्धानादिति परित्यक्तं भवति, तस्य प्रामाण्यम् अङ्गीकृतम्। अन्यविषये अर्थवादविषये एव एतादृश नास्ति अस्ति इति वार्तिककाराणां मतम्। अर्थवादस्य स्वार्थे प्रामाण्यं नास्ति इति स्वार्थे प्रामाण्यं नास्ति कारणानां मतम्। अर्थवादानां स्वार्थे प्रामाण्यं नास्ति इति भाष्यकाराणां मतम्। स्वार्थेपि सत्यताम् अपरित्यज्यैव अत्र धर्मे, यतोपि सर्वोपि वेदः धर्मे प्रमाणम् इति खलु उच्यते, अतः धर्मसम्बन्धकल्पनाय लक्षणया प्राशस्त्यं प्रतिपाद्यते इत्युक्तम्। एकं वाक्यं शृण्वन्तु, भूतार्थवादानां स्वार्थे आदित्योजोपः इत्यादिस्थले प्रामाण्यम् इति वक्तुं न पार्यते, एकत्वं वक्तुं प्रत्यक्षतया भेदस्य दृश्यमानत्वात्। अन्यत्र स्थले वायुर्वैक्षेपिष्ठा देवता अयमेव इदमेव वाक्यम् अर्थवादः। अनन्तरं तावत् अन्यो विषयः, वायुः शीघ्रगामिनी देवता इत्यस्मिन् अर्थे तात्पर्यं नास्ति। वायुः शीघ्रगामिनी वायुः अस्मिन् यागे देवता इति कृत्वा प्राशस्त्यम् अभिवर्ण्यते इत्युच्यते। परन्तु तथा तावन्मात्रमुक्ते स्वार्थसत्यत्व अभावे शीघ्रगामिनी देवता अत्र देवता भवति इति कृत्वा शीघ्रं फलं ददाति इति कृत्वा तादृशो वायुः इति विशेषणं कर्तव्यं किल सर्वेषाम्।
एवम् अर्थवादानां वस्तुतः सः स्वार्थसत्यत्वेव असत्यत्वेव अस्माकं आग्रहो नास्ति चुच्येत चेत् सर्वत्रापि एक एव अर्थवादो भवतु. एक वायुर्वेक्षेपिष्ठा देवता इत्येतावन्मात्रवाक्यमेव सर्वत्रापि अर्थवादो भवतु. तस्य अर्थस्य अस्माकं प्रा सत्यत्वैव असत्यैव यत्र कुत्र यत्र कुत्रापि भिन्नभिन्नरूपेण अर्थवादानां प्रतिपादनात् ईदृशलक्षणत्वात् अस्य प्राधान्यम्, ईदृशलक्षणत्वात् अस्य निन्दत्वं. यतोहि तस्मात् बर्हिषरजतन्नदेयमिति वदन्ति, तस्मात् रजतन्नदेयमिति वर्तते, परिचित लभ्यते इति सम्प्रदायः. शाखान्तरेण बर्हिषि इत्यस्य इत्यपि पदं स्यान्नाम इत्यन्यो विषयः. यतोहि अनन्तरं संवत्सरे एव अस्य रोदनं भवति इति अस्य संवत्सरे गृहे रुदन्ति इति वाक्यं वर्तते. एतद्दोषवत्वात् रजतन्नदेयं, तत् निन्द्यं. निन्द्यमिति तात्पर्यं वर्तते का, परन्तु रजतन्नदेयम् इत्युक्ते अस्य संवत्सरात् गृहे रुदन्ति इति केवलं स्वार्थमात्रपरत्वं नास्ति इत्युच्यते चेत् अयं दोषो न स्यात्, केवलं निन्द्यमित्येव वक्तव्यम् इति वदन्ति. एतादृशानां फलानाम् अर्थवादप्रतिपादितानां फलानां फलत्वं, परन्तु फलत्वं नायाति. निन्द्यत्वं प्रकारेण ये दोषाः प्रतिपाद्यन्ते तेपि आगच्छन्ति. एतन्मूलकतयैव स्मृतयः निरुक्ता निरुक्ताः ऋषिभिः. यद्येवम् अर्थवादसत्यत्वं न स्वीक्रियते तर्हि फलप्रतिपादनानि व्यर्थानि भवेयुः. परन्तु फलत्वं न इत्यस्य को वा अर्थः इत्युक्ते, इदानीम् अत्र आगताः वयं सम्भावनार्थम् आगताः सत्यं वक्तव्यमिति चेत् अस्तु वा न वा. एवञ्चेत् इदानीं शाल्दीयते, इदम् आनुषङ्गिकम्. अस्य शाल्दीयते इति फलमुद्दिश्य नागतं, सम्भावना दीयते इत्येव आगतम्. एतादृश आनुषङ्गिकफलानि फलत्वेन यदा सम्भावना लभ्यते इति आनुषङ्गिकं, तत् मनसि भावं स्वीकृत्य कल्पमात्रे उद्देश्यत्वं मास्तु. अत एव नित्यकर्मणापि फलं वर्तते, तादृशफलम् अनुभवति, परन्तु फलं फलत्वेन न स्वीकृह्णाति इति विद्यारण्यस्वामिभिः भाष्यादौ सस्पष्ट. फलकामना सङ्कल्पेन अनुष्ठितत्वं काम्यत्वम्, एवञ्च उभयमपि साधु इति वैश्वदेव शब्दस्य अर्थवादानां स्वार्थे सत्यत्वं तर्हि वैश्वदेव सम्पन्नं सम्पन्नं व्याकरणं नो चेदपि व्याकरणं नानुमनुते तावता हानिर्नास्ति. साक्षात् श्रुतिप्रतिपादिते इतरत्र तदेव मया उक्तं, तत् गृहीत्वा एतैः प्रतिपादितं, एतैः अयं निर्णयः इति नोक्तं, नो चेते इत्यप्युक्तम्. अष्टानां यागानां वैश्वदेवशब्देन कथनं तत्र निमित्तं किमिति विचारः. प्राचीनाः विश्वेदेवकर्तृकत्वात् प्रवृत्तिनिमित्तम् इत्युच्यते. एतेषु क्षत्रिन्यायेन विश्वेदेवानामपि समुदाये घटितत्वात् एकदेशनिर्देशेन समुदायनिर्देशे इत्युच्यते. उभयं समीचीनमित्येव आगच्छति. एकस्य खण्डनं किमर्थं, खण्डदेवस्यापि खण्डनं मास्तु, पूर्वेषामपि मास्तु इत्येव इदानीं निर्णयः. उत्पादनं तैः यथा कृतं तत् भाष्यकारमतेन समीचीनं, तत्र विप्रतिपत्तिर्नास्ति. अन्यो विषयः इति चेत् सः महान् विषयः, न केवलं मित्रेषु अर्थवादेषु प्रतिपादितेषु न पूरणीयं, बहूनि वर्तन्ते. वस्तुतः वेदभागे भागत्रयम् अर्थवादरूपेण वर्तते. परन्तु तत्र कलिना दृष्टं सामा इत्यधिकारे कालेयमिति, परन्तु अत्र असुरोत्कालनिमित्तत्वात् कालेयत्वं वेदे प्रतिपाद्यते. एवं सति पाणिनिवेदयोः विरोधः भवतु. अर्थवादस्य स्वार्थे सत्यत्वं स्वीक्रियते चेत् एवं प्रतिपादितम् व्याकरणे एकेनैव धातुना एकं पदं निष्पन्नं भवति. आचार्याः व्याकरणे पाणिनीये एकेनैव धातुना प्रत्ययसंयोगेन एकं पदम् उत्पन्नं भवति. प्रत्ययाः अनन्तरं भवन्तु इति चेत् अर्थविशेषे सः अन्यविषयः.
द्वित्रैः धातुभिः एकैकं पदम् एकैकं वर्णं स्वीकृत्य निरुक्तकारैः पदानि निरुच्यन्ते. तर्हि तस्य अस्य भेदो व्याकरणेष्वपि तादृशम् एतस्य मतम् तत्र एकस्मिन्नेव पदे प्रकृतिप्रत्ययविभागोऽपि भिद्यते. प्रकृतिप्रत्यय भवतु, प्रकृतिप्रत्ययविभागः अर्थभेदेन भिद्यतां नाम अतः एतावता वैश्वदेवपदं नामधेयम् इति सिद्धान्तं निरूप्य नामधेयं भवति इति भवति आधुनिकानां मतम् इति तदेव उक्तम्. एव खलु ग्रन्थः अन्तिमः, अनन्तरं तादृशग्रन्थः को वा दृश्यते. अत्र उत्पत्तिशिष्टगुणबलीयस्त्वसहकृत तत्प्रख्यन्यायेन नामधेयत्वम् इति. किमर्थम् इत्युक्ते सामान्य तत्प्रख्यन्यायस्तु उपपादितः. अत्र विश्वदेवः कथं प्राप्ताः इत्युक्ते एकस्मिन् विश्व अग्निहोत्रन्यायेन इति उक्तं खलु. तत्र आमिक्षायागे विश्वदेवाः प्राप्ताः इति कारणेन तत्प्रख्यन्यायः वर्तते. समीचीनं समीचीनं. तत्र वदामि, यदि मया विश्वदेवदेवताकत्वमेव प्रवृत्तिनिमित्तम् उच्येत तर्हि अष्टस्वपि विश्वेषां देवानां प्राप्तिः वक्तव्या भविष्यति. तथा तु नोक्तं खलु, मया विश्वदेवदेवताकहविष्कयागसमुदायाश्रयत्वम् इति. वैश्वदेवपदस्य शक्य अस्ति अस्त्येव सर्वत्र तत्प्रख्यन्यायः तत्प्रख्यशास्त्रम् अपेक्षितं. प्रवृत्तिनिमित्तं यदि विश्वदेवदेवताकत्वम् उच्येत तदानीम् अष्टसुपि यागेषु विश्वेषां देवानां प्राप्तिः वक्तव्या. प्रवृत्तिनिमित्तं तथा तु नोक्तं खलु. एवञ्च एवञ्च किञ्चित् अत्र तत्प्रख्यन्यायस्य एतावन्मात्रविषये सञ्चारः भवति. किञ्चित् देवतासमर्पकत्वम् इति स्वीक्रियते. विश्वदेवदेवताकयागघटितसमुदायाश्रयत्वम् इति खलु प्रवृत्तिनिमित्तम् उक्तं. तर्हि विश्वेषां देवानां मया कियत्पर्यन्तं सम्बन्धः वक्तव्यः? एकयागपर्यन्तं सम्बन्धः उच्यते चेदपि प्रवृत्तिनिमित्तं सम्पन्नं. एकस्मिन् अतः तर्हि तु विश्वदेवदेवताकत्वमेव प्रवृत्तिनिमित्तम् उच्येत. नामधेयत्वम् अभिमुच्यते. परन्तु तर्हि तैः किमर्थम् एवमुक्तम्? उत्पत्तिशिष्टगुणबलीयस्त्व सहकृत तत्प्रख्यन्यायेन इति उक्तमस्ति. तत्प्रख्यन्यायः तत्प्रख्यन्यायस्य आवश्यकता तत्प्रख्यन्यायस्य आवश्यकता एतावन्मात्रविषये एव वर्तते. अर्वणः नामधेयम् इति कथने दोषः. विश्वदेवेन जेता इति देवताप्रतिपादकत्व नारायणसिंहन् तत्र वैश्वदेवेन जेता इत्यत्र देवताविधायकत्वम् इति यदुक्तं तत् तत्प्रख्यन्यायेनैव अन्यत्र सिद्धम् इति कृत्वा अनेन देवताभिः नाङ्गीक्रियते. वैश्वदेवेन यक्षे इत्यादि सङ्कल्पः अपि उच्यते. नाम्ना विना नाम सङ्कल्पः भवति वा? नामातिरिक्तपदेन सङ्कल्पः, अनुवादकपदेन सङ्कल्पः इति वा? सर्वेषु इयं प्रार्थना समयः बहु गतः इति कृत्वा उपसंहर्तव्यमेव. वक्तव्यं तत् सर्वम् उक्तं, तद् तदुपरि सिद्धान्तितम्. अयं तु शङ्का इयं तु शङ्का आस्तां पुनर्विचारणीयं. अनन्तरम् इदानीं विंशतिनिमेषेषु सुब्रह्मण्यगणपाडिभिः न्याये वाक्यार्थविचारः समापनीयः. आरभ्य समापन कैः? सुब्रह्मण्यगणपाठि तैरुक्तं मन्मुख मन्मुखात् ते वदन्ति. एकनिमेषो जायते इदानीं भङ्गो जायते. आगच्छन्तु शीघ्रं. चत्वारिंशदुत्तरपञ्चघण्टा विंशतिनिमेषाः सन्ति.
षड्वादने समापनीयमिति निर्वाहकाणां वचः मन्मुखेन उच्यते.